How are you, my dear kids? Today, let us study new lesson. शुभ मध्याह्नः. वयं सर्वे अधुना नूतनं पाठं पठामः. पाठस्य नाम सौहार्दं प्रकृतेः शोभा. परस्पर सद्भाव ही प्रकृति की शोभा है. प्रेम ही प्रकृति की शोभा है. किसी का भी तिरस्कार नहीं करना चाहिए. इसमें एक नाटिका के द्वारा यह संबोधित किया गया है. तो हम अभी देखेंगे. संक्षिप्त में विवरण. समाज में मेल जोल बढ़ाने की दृष्टि से इस पाठ में पशु पक्षियों के माध्यम से समाज में स्वयं को दूसरों से श्रेष्ठ दिखाने के प्रयास को दिखाते हुए प्रकृति माता के माध्यम से अंत में यह दिखाने का प्रयास किया गया है कि सभी का यथा समय अपना अपना महत्व है तथा सभी एक दूसरे पर आश्रित है. अतः हमें परस्पर विवाद करते हुए नहीं अपितु मिलजुल कर रहना चाहिए. तभी हमारा कल्याण संभव है. यहाँ स्वार्थी और आत्म केंद्रित बनने की अपेक्षा परोपकारी एवं सहयोगी बनकर सर्वजन हिताय कार्य करने की प्रेरणा दी गई है और इस मंत्र को चरितार्थ करने की शिक्षा दी गई है. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. वनस्य दृश्यं समीपे एव एका नदी वहति. So the first scene is of forest. The river flows. संधि जान लेते हैं. वनस्य दृश्यं समीपे एव धन एका एवैका वृद्धि संधि. एकः सिंहः सुखेन विश्राम्यते. तदा एव एकः वानरः आगत्य तस्य पुच्छं धुनोति. एकः सिंहः सुखेन विश्राम्यते. तदा एव एकः वानरः आगत्य तस्य पुच्छं धुनोति. एक सिंह आराम कर रहा है. On the same time, a monkey comes and plays with the tail of a lion. A lion is taking rest. At the same time, a monkey comes and plays with the tail of a lion. क्रुद्धः सिंहः तं प्रहर्तुम् इच्छति. परं वानरः तु कुर्दित्वा वृक्षम् आरूढः. क्रुद्धः सिंहः, गुस्सा आया हुआ सिंह, तम प्रहर्तुम इच्छति, उसे मारने के लिए. परंतु वानरः तु कुर्दित्वा, वानरः तु वानर कुर्दित्वा वृक्षम आरूढ़ः. It goes on a tree. तदा एव अन्यस्मात् वृक्षात् अपरः वानरः कर्णम् आकृष्य पुनः
वृक्षोपरि आरोहति. At the same time, some more monkeys plays with the ears of the lion, and by doing this again they climb on a tree. वृक्षम उपरि आरोहति एवमेव वानरः वारं वारं सिंहं तुदन्ति. In the same way, all the monkeys were teasing a lion. क्रुद्धः सिंहः इतस्ततः धावति. A lion runs here and there. गर्जति, roars, param, param. But किमपि कर्तुम् असमर्थः एव तिष्ठति. किमपि कर्तुम् असमर्थः एव तिष्ठति. वानराः हसन्ति. वृक्षोपरि च विविधाः पक्षिणः पक्षिः पक्षी पक्षिणः बहुवचन अपि सिंहस्य एतादृशीं दशां दृष्ट्वा हर्षमिश्रितं कलरवं कुर्वन्ति. All the animals started laughing by seeing the condition of a lion. निद्राभंग दुःखेन वनराजः सत् अपि सन्नपि अनुनासिक संधि. निद्राभंग दुःखेन वनराजः. In the sad mood, Vanaraj is in the sad mood. Sannapi तुच्छ जीवैः, by these small animals. आत्मनः एकादृशा दुरावस्थया श्रान्तः सर्वजन्तून् दृष्ट्वा पुच्छति. श्रान्तः दुःखितः, सर्वजन्तुं पृच्छति. Lion asks all the animals. Okay, now let us see some new words in this. धुनोति, धू गृहीत्वा आंदोलयति, पकड़कर घुमा देता है. कर्णम आकृष्य, श्रोतम कर्षयित्वा कर्णम आकृष्य, कान खींचकर. तुदतः अवसादयतः, तंग करते हैं. कलरवम पक्षिणां कुजनम, चहचहाट को. सन्नपि होते हुए भी. विलोम शब्द देख लेते हैं. सुखेन दुःखेन, उपरि नीचैः, निद्रा जागृतिः, क्रुद्धः शान्तः, आरोहति अवरोहति. एकपदेन प्रश्नानि अत्र वयं पश्यामः. सुखेन कः विश्राम्यते? उत्तरं वदतु. सुखेन कः विश्राम्यते? सिंहः सुखेन विश्राम्यते. वानरः कूर्दित्वा कुत्र आरूढः? वृक्षम् आरूढः. सिंहस्य एतादृशीं दशां दृष्ट्वा हर्षमिश्रितं कलरवं के कुर्वन्ति? सिंहस्य एतादृशीं दशां दृष्ट्वा हर्षमिश्रितं कलरवं के कुर्वन्ति? उत्तरं वदतु. के कुर्वन्ति इति? पक्षिणः. अपरः वानरः कस्य कर्णमाकृष्य पुनः वृक्षोपरि आरोहति? अपरः मीन्स आफ्टरवर्ड्स. वानरः कस्य? सिंहस्य. अधुना पूर्णवाक्येन उत्तराणि पश्यामः. क्रुद्धः सिंहः यदा तं प्रहर्तुम् इच्छति तदा सः वानरः किम् अकरोत्? क्रुद्धः सिंहः यदा तं प्रहर्तुम् इच्छति, फील लाइक टू बीट, प्रहर्तुम् इच्छति, तदा सः वानरः किम् अकरोत्? उत्तरः. क्रुद्धः सिंहः यदा तं प्रहर्तुम् इच्छति तदा सः वानरः तु कूर्दित्वा वृक्षम् आरूढः अभवत्. One more time.
क्रुद्धः सिंहः यदा तं प्रहृतुम् इच्छति तदा सः वानरः तु कूर्दित्वा वृक्षम् आरूढः अभवत्। क्रुद्धः सिंहः वानरेभ्यः आत्मानं रक्षितुं किं किं करोति? What are the ways the lion tried to save his life? क्रुद्धः सिंहः वानरेभ्यः आत्मानं रक्षितुम् इतस्ततः धावति, गर्जति, परं किमपि कर्तुम् असमर्थः एव तिष्ठति। One more time. क्रुद्धः सिंहः वानरेभ्यः आत्मानं रक्षितुम् इतस्तितः धावति, गर्जति, परं किमपि कर्तुम् असमर्थः एव तिष्ठति। यथा निर्देशम् उत्तरत क्रुद्धः सिंहः इतस्ततः धावति इति अस्मिन् वाक्ये कर्तृपदं किम् अस्ति? कर्तृपदं तथा अत्र विशेषणः अपि अस्ति। सिंहः, क्रुद्धः सिंहः, कर्तृपदं कः कार्यं करोति पश्यतु। कः धावति? कः इतस्तितः धावति? सिंहः धावति। अतः अत्र कर्तृपदं सिंहः। वानरः सिंहस्य कर्णम् आकृष्य पुनः वृक्षोपरि आरोहति। क्रियापदं किम् अत्र अस्ति? अधुना अत्र पश्यतु। वानरः आरोहति, वानरः आरोहति। वानरः कदा आरोहति? किं किं कृत्वा आरोहति? पश्यतु। वानरः सिंहस्य कर्णम् आकृष्य पुनः वृक्ष उपरि, वृक्षोपरि, अत्र गुणसन्धि अस्ति। वृक्ष धन उपरि, वृक्षोपरि गुणसन्धि अत्र अस्ति। वानरः सिंहस्य कर्णम् आकृष्य पुनः वृक्षोपरि आरोहति। क्रियापदं किम् अत्र अस्ति? अत्र क्रियापदम् आरोहति अस्ति। पश्यन्तु। निद्राभङ्गदुःखेन सर्वजन्तून् दृष्ट्वा पृच्छति अत्र पृच्छतीति क्रियापदस्य कर्तृपदं किं प्रयुक्तम्? कर्तृपदं निद्राभङ्गदुःखेन कः पृच्छति सर्वं प्रति? वनराजः पृच्छति। अतः वनराजः एव किम् अस्ति? अत्र कर्तृपदम् अस्ति। सिंहस्य एतादृशीं दशां दृष्ट्वा हर्षमिश्रितं कलरवं कुर्वन्ति। विशेष्यपदं किम् अत्र अस्ति? विशेष्यपदं किम् अस्ति? पश्यन्तु। विशेष्यपदम् अर्थं किम् अस्ति? नाउन्, विशेषण, एड्जेक्टिव्। अत्र विशेष्यपदं किम् अस्ति इति पश्यन्तु। सिंहस्य एतादृशीं दशां दृष्ट्वा हर्षमिश्रितं कलरवं, कलरवं, कलरवं चहचहाट। किस प्रकार का चहचहाट? हर्षमिश्रितं चहचहाट। सो हर्षमिश्रितं विशेषण, कलरवं विशेष्य पद। सो कलरवम् अत्र विशेष्यपदम् अस्ति। भवन्तः सर्वे एतानि सर्वाणि प्रश्नानि पुस्तके लिखन्तु। धन्यवाद।